नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द हा गोविन्द अतः श्रीमन्नारायणीये विंशदशकः ऋषभयोगीश्वरचरितवर्णनं प्रियव्रतस्य प्रियपुत्रभूताद् आग्नेद्रराजादुदितो हि नाभिः त्वां दृष्टवानिट्टदमिष्टिमध्ये

राज्ञस्व तुल्यम सुतमर्त्यमानः स्वयं जनिश्ये हमिति भृवानः तिरोदधा भरहि विश्वमूर्ते नाबिप्रियाया मतमेरुदेव्यां त्वमं सतो भूर्ऋषभविधानः आलोकसामान्य गुणप्रभाव प्रभाविताशेष जनप्रमोदः स्वयित्रिलोकीभृतिराज्यभारं सह सहमेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गत किलानन्दपदं पदं ते ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमे मे सुवर्ष जितेन्द्रदत्ता कमनीं जयंतीम अथोदनात्मरताशयी अजीजन ततम तनूज यशा क्षिशो भर अग्रजन्न नवाभवन योगी त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः भूसुरभूयमीयुः उक्त्वा सुतेभ्योतमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतपारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचर्यां परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृष्णां महीमहीनात्मरसा विलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गक् कुटकाचले त्वं तापान् मम पा कुरु वातनाता शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गक्कुटकाचले त्वं तापान् मम पा कुरु वातनाता यदि श्रीमन्नारायणीये विंशदशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द